शान्तात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत्। शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्कं नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डलवक्षसो धारिणं शूलपाणिनं ज्वलन्तं पिङ्गळजटा शिखामुद्योतधारिणं वृषस्कन्धसमारूढं उमादेहार्थधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं शशाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्। एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। अथातो रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः। आदित एव तीर्थे स्नात्वा उदैत्य शुचिः प्रयतो ब्रह्मचारी शुक्लवासा देवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, भावोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यौ तिष्ठेतां, कर्णयोरश्विनौ तिष्ठेतां, ललाटे रुद्रास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयोः शिवशङ्करौ तिष्ठेतां, सर्वतो वायुस्तिष्ठतु, ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु, सर्वे सङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु, मागुं रक्षन्तु। अग्निर्मे वाचि श्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायोर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। पृथिवी मे शरीरे श्रिता शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। ओषधि वनस्पतयो मे लोमशु श्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। इन्द्रो मे बले श्रितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। ईशानो मे मन्युश्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि। पुनर्म आत्मा पुनरायुरागात्। पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तष्टित्वमृतस्य गोपाः। ॐ अस्य श्रीरुद्राध्याय प्रश्न महामन्त्रस्य अघोर ऋषिः अनुष्टुप् छन्दः शङ्कर्षणमूर्तिस्वरूपो योऽसावादित्य परमपुरुषस्य एष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्री साम्ब सदाशिव प्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरूढवसुबन्धात्मने अनामिकाभ्यां नमः। ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः। सर्वक्रत्वात्मने करतलकरपृष्ठाभ्यां नमः। अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखायै वषट्। निरूढवसुबन्धात्मने कवचाय हुं। ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट्। सर्वक्रत्वात्मने अस्त्राय फट्। भूर्भुवस्वरोम् इति दिग्बन्धः। ध्यानम् आपाताळनभस्थलान्त भुवनब्रह्माण्डमाविस्फुरत् ज्योतिः स्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतमेकमेषमनिशं रुद्रानुवाकान् जपन् ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रो विसिञ्चेत् शिवं। ब्रह्माण्डव्याप्तदेह वसितहिमरुचा भासमाना भुजङ्गैः कण्ठे काला कपर्धा कलितशशिकला चण्डकोदण्डहस्ताः द्रक्षा रुद्राक्षमाला प्रकटितविभवा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्त प्रकटितविभवा न प्रयच्छन्तु सौख्यम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसादनम्। ॐ श्री महागणपतये नमः। सञ्च मे मयश्च मे प्रियञ्च मेनु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमश्च मे ऋतुश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे। ॐ शान्ति शान्ति शान्तिः। ॐ ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवं बभूव ते धनुः शिवा शरभ्या यातवतया नो रुद्रमृडय। या ते रुद्रशिवा धनुरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्तापि चाकशीः। यामिषुं गिरिशन्तहस्ते विवर्षस्तवे शिवां गिरिप्रथां कुरु माहिगुं सेवुरुषं जगत्। शिवे नमसजा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। अद्य वोचदधि वक्ता प्रथमो दैव्यो भिषक् अहेगिश्च सर्वा आयम्बयन् सर्वा आश्रयातु धान्यः। असव्यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ते चेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुं हेड ईमहे। असव्यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे। अतो ये अस्य सत्त्वा नोहन्तेभ्यो करन्नमः। प्रमुञ्चदन्वनस्मयोरात्नियोज्यां याश्च देहस्तैषवः पराता भगवो वप। अवदद्यदनश्वगुं सहस्राक्षशते सुदे निशीर्य शल्यानां मुखः शिवो नः सुमना भव। द्विज्यन्दनुत्कपर्दिनो विशल्यो वानभागुमुत अनेसन्नस्येषव आगुरस्य निषङ्गतिः या ते हेतिर्मेदुष्टमहस्ते भूवते धनुः तयास्मान् विश्वतस्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अतो य इषितिस्तवारे अस्मन्निदेहितं श्रीसम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्चराय द्विषीमते पतीनां पतये नमो नमो बभ्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः दूताय हन्त्याय वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय ग्रन्थयते पदीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रिकाविभ्यो जिगागुंसभ्यो उष्णतां पतये नमो नमो सिमद्भ्यो नङ्क्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुच्चानां पतये नमो नमः विषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यश्च वो नमो नमः आयर्षभ्यो विद्यद्भ्यश्च वो नमो नमो सयद्भ्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यश्चयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः सृष्टद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। नमः आव्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंपतिभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रतपदेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षद्भ्यो रतकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुद्भ्यश्वनिभ्यश्च वो नमो नमो श्वभ्यश्वपदेभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय शतधन्वने च नमो गिरिशाय च प्रविष्टाय च नमो मेरुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जगन्याय च बुध्न्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय चाशुरताय च नमः शूराय चावविन्दते च नमो वर्मिणे च वरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रविशाय च नमो दूताय च प्रगिताय च नमो निषङ्गिने च श्रुतिमते च नमस्तीक्ष्णेशवे चायुधिने जनमस्वायुधाय च सुधन्वने जनमश्रुत्याय च पत्याय जनमकाट्याय च लेप्याय जनमशोध्याय च सरस्याय जनमोन्नाद्याय च वैशन्ताय जनमकूप्याय च वट्याय जनमो वश्याय च वश्याय जनमो मेघ्याय च विद्युत्याय जनम ऐन्द्र्याय च दप्याय जनम वात्याय च रेष्म्याय जनमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय जनमस्ताम्राय च अरुणाय जनमः शङ्काय च पशुपतये जनम उग्राय च भीमाय जनमो अग्रे वदाय च दूरे वदाय जनमो हन्त्रे च हनीयसे जनमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे जनमः शङ्कराय च मयस्कराय जनमः शिवाय च शिवतराय जनमः सीत्याय च कूल्याय जनमः भार्याय च भार्याय जनमः प्रतरणाय चोत्तरणाय जनम आधार्याय च लाद्याय जनम षष्ट्याय च पेन्याय जनम सिकत्याय च प्रवाह्याय च नम इरण्याय च प्रपद्याय जनम केवं शिलाय च क्षयनाय जनम कपर्दिने च पुलस्तये जनमो गोष्ठ्याय च गृह्याय जनम स्थल्प्याय च गेह्याय जनम खाट्याय च गवरेष्ठाय जनमो हृदयाय च निवेश्याय जनम पागुं सव्याय च सस्याय जनम शुष्क्याय च हरित्याय जनमो लोप्याय च लप्याय जन्म ऊर्ध्याय च सूर्याय जन्म पर्ण्याय च पर्णसत्याय जनमो पगुरमानाय च विघ्नते जनम आकिदते च प्रक्रियते जनमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचन्भक्तेभ्यो नम आनर्हतेभ्यो नम आमी भक्तेभ्यः द्रापे अन्तसस्पते दरिद्रनीललोहित एषां पुरुषाणामेषां पशूनां मा वेर्मा रोमो एषां किञ्चनाममत् या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने शयद्वीराय प्रभरामहे मतिं यथा नः शमषद्विपते चतुष्पते विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं वृणानो रुद्रोतनो मयस्कृते क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्चमनुरायजे पिता ददश्याम तव रुद्रप्रणीतौ मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मानो वधे पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषि मानो अस्वेषुरीरिषः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते आरार्थे गोग्नौ पूरुषग्ने शयद्वीराय सुं नमस्मे ते अस्तु रक्षा च नो अधि च देव ब्रूह्यता च नः शर्म यच्छद्विबर्हाः स्तुतिश्रुतं व्यक्तसदं युवानं मृगन्न भीमुपहत्तुमुग्रं वृणाजरिद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परिद्वेषस्य दुर्मतिरगायो अवस्तिरामगवद्यस्तनुष्व मीद्वस्तोकाय तनयाय मृडय मीडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं विधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्पन्निव बन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागुं सहस्रयोजने वदन्वाणि तन्मसि अस्मिन्यहत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाशितिकण्ठा शर्वादक्षमाचराः नीलग्रीवाशितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाश कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विपदो जनान् ये पदां पतिरक्षय ऐलबुधायभ्युदः ये तीर्थानि प्रचरन्ति शिखावन्तो निषङ्गिनः ये एतावन्तश्च भूयागुं षष्ठदिशो रुद्राभितस्तिरे तेषागुं सहस्रयोजने वदन्वाणि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचेर्दशोदे चेर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं विष्णो यश्च नोद्वेष्टितं भोजं ते ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षी अमामृतात् यो रुद्रौ अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। तमुष्टुह्यस्सु विश्वतन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमो। बिर्देवमसुरं दुवस्य अयं मे हस्तो भगवा अयं मे भगवत्तरः अयं मे विश्वभेषजो यगुं शिवाविमर्शनः ये ते सहस्रमयुतं पाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरुद्रो मा विषान्तकः तेन येन आं ध्यायस्व। ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो। ॐ शान्ति शान्ति शान्तिः। ॐ अग्ना विष्णु सजोदसेम वर्धन्तु भाङ्गिरः द्युम्नेर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे दीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च म आदीदञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे घानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्यैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे वामश्च मे मश्च मे वर्ष मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे पश्मा च मे द्रागुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमानञ्च मे सूक्तञ्च मे सुकृतञ्च मे विद्यञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपतञ्च मरुद्दञ्च मरुद्दिश्च मे क्लिप्तञ्च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियञ्च मेनु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमश्च मे दिदुश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे भूच मे सूनृता च मे अयश्च मे रसश्च मे घृतञ्च मे मधु च मे सद्दिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च म औद्भिद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे भूयवाश्च मे रञ्च मे चुश्च मे व्रीहयश्च मे यवा आश्च मे माषा आश्च मे तिला आश्च मे मुद्गाश्च मे कल्वा आश्च मे गोधूमा आश्च मे मसुरा आश्च मे प्रियङ्कवश्च मे नमश्च मे श्यामाका आश्च मे नीवारा आश्च मे अश्मा च मे मृत्तिकाश्च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च आपश्च मे वीरुदश्च म ओषधयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे तश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च मयेन्द्रश्च मे सोमश्च मयेन्द्रश्च मे सविता च मयेन्द्रश्च मे सरस्वती च मयेन्द्रश्च मे पूषा च मयेन्द्रश्च मे बृहस्पतिश्च मयेन्द्रश्च मे मित्रश्च मयेन्द्रश्च मे वरुणश्च मयेन्द्रश्च मे त्वष्टा च मयेन्द्रश्च मे धाता च मयेन्द्रश्च मे विष्णुश्च मयेन्द्रश्च मे श्विनौ च मयेन्द्रश्च मे मरुतश्च मयेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मयेन्द्रश्च मे तरिक्षं च मयेन्द्रश्च मे द्यौश्च मयेन्द्रश्च मे यशश्च मयेन्द्रश्च मे मूर्धा च मयेन्द्रश्च मे प्रजापतिश्च मयेन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च म उपागुंसुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे दिग्ग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुद्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाश्च मे चुरशाश्च मे चमशाश्च मे ग्रावाणश्च मे स्वरवश्च वरवाश्च मे दिशवनेश मे द्रोणकलशश्च मे वायव्यानश मे पूतवृष्णम आदवनीयश्च म आग्निः द्राणञ्च मे हाविर्धानञ्च मे गृहाश्च मे सदाश्च मे पुरोडाश आश्च मे पटदाश्च मे वारुदश्च मे स्वघाकारश्च मे। अग्निश्च मे घर्मश्च मे रक्ष मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवीश मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गुलयोदिशश्च मे यज्ञेन कल्पं मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुदुश्च मे व्रतं च मे होरात्रयोः वृष्ट्या बृहन्तरे च मे यज्ञेन कल्पेताम्। गर्भाश्च मे वत्साश्च मे द्रविश्च मे द्रवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावीश्च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च मे उक्षा च मे वशाशमर्षवश्च मे वेहच्च मे नड्भाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पताम प्राणो यज्ञेन कल्पताम पानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतागुं श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम्। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुष्षष्ठ मे षष्ठौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे षट्चत्वारिंशच्च मे वाजश्च प्रसवश्चाविजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियस्यान्त्यायनस्यान्तश्च भुवनश्च भुवनश्चाधिपतश्च। ॐ इडा देवहोर्मनुर्यज्ञनि बृहस्पतिरुक्ता वदानिशगुं शिशद्विश्वे देवासु उक्तवाच प्रतिविमा धर्मा माहिगुं सीर्मधुमनुष्ये मधुजनुष्ये मधुवक्ष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभा पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ जातवेदसे सुनवाम सोमं राति यतो निदः दिवेदः स नः पर्षदति दुर्गाणि विश्व नावेव सिन्धुं दुरितात्यग्निः ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनी कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये। सुतरसितरसे नमः। अग्ने त्वं पारया नव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष पृथ्वी बहुला न उर्वी भवतोकाय तनयाय संयो विश्वानि नो दुर्गः जातवेदः सिन्धु नावादुरिताति पश्यि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूनां कृतनाजितगुं सहमानमुग्रमग्निगुं कुवेम परमासदस्तात् तनः पर्षदति दुर्गाणि विश्वा क्षामग्धेवो अतिदुरितात्यग्निः रत्नोऽसि कमेभ्यो अध्वरेषु सनाच होत नव्यस्य सत्सि स्वाञ्च अग्ने तनुवं पिप्रयस्वास्म्यभ्यञ्च सौभगमाय जस्व गोभिर्जुष्टमयि जोनिषिक्तन्तवेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवी लोक इह मादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।